ऐं ह्रीं श्रीं श्रीललिता अष्टोत्तरशतनामावलि अर्चनां करिष्ये ॐ रजताचलशृङ्गारक्रमध्यस्तायै नमो नमः ॐ हिमाचलमहावंसभावनाय नमो नमः ॐ शङ्करार्ताङ्गसौन्दर्यशरीराय नमो नमः ॐ लसत्मरगधस्वच्छविग्रहायै नमो नमः ॐ महा महातिशयसौन्दर्य लावण्याय नमो नमः ॐ शशाङ्गशेखरप्राणवल्लभायै नमो नमः ॐ सदा पञ्चदशात्मैक्यस्वरूपायै नमो नमः ॐ वज्रमाणिक्यकटकिरीटायै नमो नमः ॐ निढलायै नमो नमः ॐ भस्मरेकाङ्कितलसन्मस्तकायै नमो नमः ॐ विकचाम्भोरुगदढलोचनाय नमो नमः ॐ सरचां भेयपुष्पाभयं नासिकायै नमो नमः ॐ सरच्चां भेयपुष्पाभयं नासिकायै नमो नमः ॐ लसत् कनकताटङ्कं युगलायै नमो नमः ॐ मणितर्पणसङ्गासकपोलायै नमो नमः ॐ ताम्भूलपूरिधस्मेर वधनायै नमो नमः ॐ सुभगवद्दाडिमीबीजम् रथनायै नमो नमः ॐ कम्बुभोगसमचाय कन्धराय नमो नमः ॐ स्थूलमुक्ताबलोधार सुकारायै नमो नमः ॐ गिरिशभद्रमाङ्गल्य मङ्गलायै नमो नमः पद्मपाशाङ्कुशलसत्कराब्जायै नमो नमः ॐ पद्मकैरवमन्धार सुमालिन्यै नमो नमः ॐ सुवर्णकुम्भयुक्माभ सुगुसायै नमो नमः ॐ रमणीयचतुर्भाहु संयुक्तायै नमो नमः ॐ भूषितायै नमो नमः ॐ बृहत्सौवर्णसौन्दर्य वसनायै नमो नमः ॐ बृहन्निधम्बविलसत् रसनायै नमो नमः ॐ सौभाग्यजातशृङ्कार मध्यमायै नमो नमः ॐ दिव्यभूषणसन्धोग रञ्जितायै नमो नमः ॐ पारिजातगुणाधिक्य पदाब्जायै नमो नमः ॐ सुपद्मरागसङ्घास शरणायै नमो नमः ॐ कामकोटिमहापद्म पीठस्थायै नमो नमः ॐ श्रीकण्ठनेत्रकुमुद चन्द्रिकायै नमो नमः ॐ सचामररमावाणी विजितायै नमो नमः ॐ भक्तरक्षणधाक्षिण्य कटाक्षायै नमो नमः ॐ भूदेशालिङ्गनोद्भूतम् पुलकाङ्ख्यै नमो नमः ॐ अनङ्कजनकाभाङ्ख वीक्षणायै नमो नमः ॐ ब्रह्मोपेन्द्रशिरोरत्न रञ्जितायै नमो नमः ॐ सचीमुख्यामरवतु சேவித நமோ நம லீலா கல்மண்டாயை நமோ நம அமத்தி சமூதா நமோ நம ஓம் ஏதிரசாம் ராஜ धायिकायै नमो नमः ॐ पादुकायै नमो नमः ॐ देवर्षिभिस्तूयमान वैभवायै नमो नमः ॐ कलसोद्भवदुर्वास पूजितायै नमो नमः ॐ मध्येभक्त्र षड्भक्त्र वत्सलायै नमो नमः ॐ श्रीचक्रराजमहायन्त्र मध्यगायै नमो नमः ॐ चितग्निकुण्डसम्भूत सुदेहायै नमो नमः ॐ शशाङ्कण्डसंयुक्त मकुटायै नमो नमः ॐ मत्तहंसवधूमन्द गमनायै नमो नमः ॐ वन्दारुजनसन्धोघ बंदिताय नमो नम ओ अर्मुखनानंद नमो नम ओ पतिव्रता भलदाई नमो नम ओं अव्याजुणाभूर भूरितायै नमो नमः ॐ निरन्तरचिदानन्द संयुक्तायै नमो नमः ॐ सहस्रसूसंयुक्त प्रकाशायै नमो नमः ॐ रत्नचििन्धामगृह मध्यस्थायै नमो नमः ॐ हानिवृद्धिगुणाधिक्य रहितायै नमो नमः ॐ महापद्माटवीमध्य महा निवासायै नमो नमः ॐ जाग्रत्स्वप्नसुषुप्तीनाम् साक्षिभूत्यै नमो नमः ॐ महापापौगपानां विनाशिन्यै नमो नमः ॐ पञ्जनायै नमो नमः ॐ समस्तहृदयां भोज निलयायै नमो नमः ॐ मन्दिरायै नमो नमः ॐ सहस्रारसरोजात वासितायै नमो नमः ॐ पुनरावृद्धिरहितः पुरस्तायै नमो नमः ॐ वाणी गायत्री सावित्री सन्नुदायै नमो नमः ॐ प्रमाभूमिसुधाराद्य पदाब्जायै नमो नमः ॐ लोपामुद्रास्थितश्रीमच्चरणाय नमो नमः ॐ सहस्ररतिसौन्दर्यं शरीरायै नमो नमः ॐ भावनामात्रसन्तुष्ट हृदयायै नमो नमः ॐ विज्ञान सिद्धिदायै नमो नमः ॐ त्रिलोचनकृतोल्लास भलदायै नमो नमः ॐ श्रीसुधाप्तिमणिद्विभै मध्यगायै नमो नमः ॐ दक्षात्परविनिर्भेद साधनायै नमो नमः ॐ श्रीनादसोधरीभूद शोभितायै नमो नमः ॐ चन्द्रशेखरभक्तार्थी पञ्जनायै नमो नमः ॐ सर्व उपाधिविनिर्मुक्त चैतन्यायै नमो नमः ॐ फलदायै नमो नमः ॐ सृष्टिस्थितिस्तिरोधान सङ्कल्पायै नमो नमः ॐ मध्यगायै नमो नमः ॐ अनाद्यन्धस्वयंभूत दिव्यमूर्त्यै नमो नमः ॐ भक्तहं सपरिमुख्य नियोगायै नमो नमः ॐ मातृमंडल संयुक्त ललिताये नमो नम महासत्व भंडमशा नमो नम ओं क्रूरभंडशिछेद निभुणा नमो नम ऊँ धात्रुदसुराधीश सुकदायै नमो नमः ॐ चण्डमुण्डनिशुम्भाधि खण्डनायै नमो नमः ॐ रक्ताक्षरक्तजिह्वादीं शिक्षणायै नमो नमः ॐ महिषासुरतो निग्रहायै नमो नमः ॐ अप्रकेशमहोत्साह कारणायै नमो नमः ॐ महेशयुक्तनटन तत्परायै नमो नमः ॐ निजभर्तृमुगाम्भोज सिन्धनायै नमो नमः ं वृषभध्वज विज्ञान भावनायै नमो नमः ॐ जन्ममृत्युजरारोघ पञ्जनायै नमो नमः ॐ विधेयमुक्तिविज्ञान सिद्धिदायै नमो नमः ॐ काम क्रोधा दिशत वर्ग है नमो नमः वोम श्री राजा राजा चिदापद है सरोजा नमो नमः वोम सर्ववेदां दसिधां दै सुधत्वा नमो नमः ं निधानायै नमो नमः ॐ अशेषदुष्टधनुजसूधनाय नमो नमः ॐ साक्षात् श्रीदक्षिणामूर्तिमनोज्ञायै नमो नमः ं हयमेधाग्रसम्भूज्य महिमायै नमो नमः ॐ दक्षप्रजापतिसुधावेषायै नमो नमः ॐ सुमभानेक्षुको दण्ड मण्डितायै नमो नमः ॐ नित्ययौवनमाङ्गल्यं मङ्गलायै नमो नमः ॐ महादेवसमायुक्तं महादेव्यै नमो नमः ॐ चतुर्विंशतितत्त्वैकं स्वरूपायै नमो नमः ॐ ऐं ह्रीं श्रीं ॐ या देवी सर्वभूतेषु दुर्गा लक्ष्मी दुर्गालक्ष्मीसरस्वतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः श्रीललिता अष्टोत्तरसतनामावळि सम्पूर्णम् ॐ